गीता अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ध्यायासि चेत् कर्मणस्ते माता बुद्धिर्जनार्दन तक्किं कर्माणि घोरे मां नियोजयसि केशव। यामि श्रेणेव वाक्येन बुद्धिं मोहायसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति न हि कच्चिक्षणामपि जातु तिष्ठत्या कर्मकृत् कार्यते ह्यावासः कर्म सर्वसः प्रकृतिजैर्निर्गुणैः कर्मेन्द्रियाणि संयम्य या आस्ते मनसा स्मरान् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्ता स विशिष्यते। नियतं कुरु कर्मत्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि चातेन प्रसिद्ध्यते धा कर्मणः यज्ञार्थात् कर्मण्योऽन्यत्र लोकोऽयं कर्मबन्धनः तदार्थं कर्म कौन्तेय मुक्तासङ्गसमाचरा। सः यज्ञाः प्रजा सृष्टा पुरोवाच प्रजापतिः अनेन प्रशविश्वध्वम् एषा वो सृष्टा कामादुक् देवान् भावयातानेन ते देवा भावयन्तु वः परस्परं भावयन्ताः श्रेयाः परमवास्यदाः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञा भाविताः तैतर्थाना प्रदायभ्योः यो भुङ्क्ते सेना एव सः। यज्ञासृष्टासिना सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पापाः ये पचां त्वजात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवाः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तायति यतिह यः अघायु इन्दिरामाः मोघं पार्थ स जीवति। यस्वात्मा रतिरेव स्यात् आत्मा तृप्तस्य मानवाः आत्मन्येवाच सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्या कृतेनार्थः न कृते नेहा कश्चन न चास्या सर्वभूतेषु कच्चिद्दत्ता व्यापाश्रयाः तस्मादासक्ता सततं कार्यं कर्म समाचरा असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मण्यैवाह संसिद्धिम् आस्थिता जानकादायः लोकसङ्ग्रहमेवापि सम्पस्यान् कर्तुमर्हसि यद्यथाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते नेमे पार्थास्थिता कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तामावाप्तव्यं वर्ता एव च कर्मणि यादिह्यावं न वर्तेय जातु कर्मण्यतन्दितः
मम वर्तानुवर्तन्ते मनुष्याः पार्थ सर्वशः उस्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहम् संकर्यस्य च कर्तास्यम् उपाहन्यामि महाप्रजाः सक्ताः कर्मण्या विद्वांसः यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्ताः चिकीर्षोल्लका संग्राहम् न बुद्धिभेदं जानायेत् अज्ञानं कर्म संघिनां जोषायेत् सर्वकर्माणि विद्वान् युक्ता समाचरान् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्काराविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मा विभागयोगः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः संज्ञाते गुणकर्मासु ताना कुस्सन्ना विधो मन्थान् कुस्सन्ना भिन्ना विचलायेत् मयि सर्वाणि कर्माणि सन्न्यासात् आत्मचेतसा निरासी निर्ममो भूत्वा युद्धस्व विगतज्वरः एमे मतामिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयान्तः मुच्यन्ते तेऽपि कर्मभिः एत्वेतादभ्यासूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानाभिमूढांस्तान् विद्धि नष्टान चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानासि प्रकृतिं यान्ति भूतानि निग्रहाः किं करिष्यति इन्द्रियास्येन्द्रियास्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्हावसमागच्छत् तौ हस्या परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अदाकेन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नापि वर्षेय भलादिवा नियोजितः श्रीभगवानुवाच कामा एषा क्रोधा एषा रजोगुणा समुद्भवः महासनो महापात्मा विद्वेनामिह वैरिणां धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यथोल्भानावृतो गर्भः तदा तेनेधमावृतम् अवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामारूपेण कौन्तेय दुष्परेणानलेन च इन्द्रियाणि मदो बुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्वेष्या ज्ञानामावृत्य देहिनां तस्मात् त्वामिन्द्रियाण्याधौ नियम्य भरतर्षभा पानं प्रजाहिह्येनं ज्ञानाविज्ञाननाशनम् इन्द्रियाणि परं याहुः इन्द्रियैभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परसस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्थाप्यात्मानमात्माना जहि शत्रुं महाबाहो कामारूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयदशोऽध्यायः समाप्तः। ॐ शान्ति शान्ति शान्तिः।